राजे वामभागम् इभेना ऋष्वे मनः प्रसिदेन्द्रो नानोस्तासि विद्य रक्षसस्तविष्ठैः तव प्रमाज आशुया पतन्त्यनस्पृशत शता शोषुजानः तपोगश्यज्ञे जुह्वा पतङ्गानसंवितो विसृज विश्वगुल्काः प्रतिस्पशो विसृजतोर्णितमो भवापायल्विषो अस्या अलब्धः यो नो दोले अगजगोषो यो अन्यग्ने मागिष्टे यदिरादर्शेते उदग्ने दष्ट प्रत्यापनश्वन्यमित्रागम् ओषतात्तिग्महेदे यो नो अराजिगो समिधानचक्रे नीचा तन्धक्षदसन्नशुष्कम् ऊर्ध्वभव प्रतिविद्याद्यस्मदाविष्कृणश्वदैव्यान्यग्ने अवस्थिरादनहियातजोनान् जामिमजामिम् प्रवृणेः शत्रून् स ते जानाति सुमतीयविष्ठय एव ते ब्रह्मणे गातुमैरत् विश्वान्यस्मै सुदिनानि रायोद्युम्नान्यल्यो विदुरो अभिद्योत् सेदग्ने अस्तु सुभगः सुरार्यस्त्वानित्येन हविषाय उक्तैः पिप्रेषदिस्व आयुषि दुरोणे विश्वे तस्मै सुदिना सा सदिष्टिः अर्चामि ते सुमतिङ्गो यर्वाक्सन्ते भावता जलताभियङ्गीः स्वश्वास्त्वादुरथामर्जये भास्मे क्षत्राणि धारयेरनुद्यो इह त्वा भूर्याचरेदुपत्मन् दोषावस्पर्धे दिवागं समनुद्यो क्रीडन्दस्त्वा सुमनसः सप्रेमाभिद्युम् नारस्थिवानं सोजनानाम् यस्त्वा स्वस्वस्य हिरण्यो अग्न उपयाति वसुमता रथेन तस्य त्राता भवति तस्य सखायस्त आदित्यमानुषग्जुजोषत महारुजामि बन्धुता वचोभिस्तन्माभिदुर्गोतमादन्वियाय तन्नो अस्य वचदश्चिगिद्धिहोदर्यविष्ठशुक्रतोदमूनाः अश्वप्रजस्तरणयः सुषेवातन्द्रासामृगा अश्रमिष्ठाः ते पायवः सद्भियम् च निषद्याग्नेतवनः पान्त्वमूरा ये पायवो मामतेयन्ते अग्ने पश्यन्तो अन्धन्दरितारक्षन् रक्षतान् सुकृतो विश्ववेदादिप्सन्त इद्रिपवो नादेवुः त्वया वयगो सधन्यस्तोतास्तव प्रणीत्यश्यामवाजाय उभाषगो सासोदय सत्यराजेणष्ठुया गृणः क्रयाना अयाते अग्ने समिधा विधेम
प्रतिस्तोमगोषस्य मानङ्गृभाय दहाशसो रक्षतः पाह्यस्मान् द्रोहो निजो मित्रमहो अभद्यात् रक्षोहणं वादिनमादिघर्मि मित्रं प्रतिष्ठमुपयामि शर्मा शिशानो अग्निः क्रतुभिः समिद्धः स नो दिवासरिषः पातु नक्तम् विज्योतिषा बृहता भात्यग्निराविर्विश्वानि गृणते महित्वा प्रादेवीर्माया सहते दुरेवाशिषिते शृङ्गे रक्षते विनिक्षे उत स्वानासो दिविषन्त्वग्ने स्तिग्मायुधा रक्षसे हन्तवा मलेजिरस्य प्ररुयन्ति भामानवरन्ते परिबाधो अदेवीः द्रविणोदाद्रवीणसो द्रविणोदाद्रविणोदाद्रविणोदाद्रवीणसस्तुरस्य दुरस्य द्रवीणसो आयुरित्यायुः फाल्गुणे मासि पूर्णाया उत्तरक्षेन्दुवासरे गोविन्दराजो भगवान् प्रादुराशीर्महामुने श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।
Sarasida
नाथो नाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद। प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।